गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्गीताभाष्यतात्पर्यचन्द्रिकायां द्वितीयोऽध्यायः तत्र दशमः श्लोकः तस्य अनुवर्तनभागः। तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये सीदमानमिदं वचः। तदत्र अत्र हृषीकेशत्वोक्तिफलितं वक्ष्यमाणशास्त्रप्रामाण्याद्युपयुक्तं वक्तुः पुरुषस्य सर्ववैलक्षण्यं परमपुरुषः इति दर्शितम् इत्येतावत्पर्यन्तम् आलोकितम्। यद्यप्यसौ हृषीकेशत्वात् पार्थस्य हृषीकादिकं सर्वं संकल्पमात्रेण नियम्य भूभार अवतरणाय प्रेरयितुं समर्थः, तथापि जगदुपकृतिमर्त्यतया पार्थ तदितरात् साधारणपुरुषार्थोपाय शास्त्रोपदेशद्वारा प्रवर्तयति इति भावः। अयं तु हृषीकेशः हृषीकाणाम् इन्द्रियाणाम् ईशः, केवलं स्वस्य हृषीकाणाम् इति न, सर्वेषां हृषीकाणाम् ईशः अयम्। अतः पार्थं प्रेरयितुं केवलं तदिन्द्रियप्रेरणाद्वारा एव समर्थः आसीत्। तथापि भूभार अवतरणम् इत्याकारकं साधारण उपदेशादिद्वारा संपूर्णस्य प्रपंचस्य कृते भवेत् इति धिया, अयम् उपदेशद्वारा एव भवेदिति धिया अत्र सः परमपुरुषः हृषीकेशः सन्नपि उपदेशाय प्रवृत्तः अभवत् इति भावः। शास्त्रोपदेशद्वारा एव प्रवर्तयति। कुतः? अयं तु जगदुपकृतिमर्त्यः, केवलं पार्थस्य उपकारः एव तन्मनसि नास्ति, तस्य संकल्पे नास्ति, सम्पूर्ण जगदुपकारः अस्ति। अतः जगदुपकारः कार्यः, केवलं प्रेरणां कृत्वा भूभार अवतरणम् एतद्वारा कारयामि चेत् केऽपि न जानीयुः तत्तादृशम् अर्थतत्त्वम्। अतः उपदेशद्वारा, तदपि शास्त्रोपदेशद्वारा एव सर्वेषाम् उपकारः कार्यः इति धिया एव अयं रणरङ्गे पार्थं तं व्याजीकृत्य उपदेशार्थम् आरम्भम् अकरोत् इत्यर्थः इति। उपदेशद्वारा एव प्रवर्तयति इति भावः। यद्वा इति व्याख्यानान्तरम्। अयं तु अर्जुनः धीरः, अर्जुनं हृषीकेशतया स्वयं प्रक्षोभ्य प्रहसन्निव जगदुपकाराय शास्त्रमुवाच। स्वयं एषः हृषीकेशः, अतः तं प्रेरयन्, प्रेरणां तु तम् अकरोत् ऋषिकेशत्वात् तदीयम् इन्द्रियं प्रेरयति, परन्तु इमम् उपदेशं तु जगदुपकाराय करोति इति वा स्वीकर्तुं शक्यते। उपदेशद्वारा तस्य प्रवर्तनम् इति भावः एकः। उपदेशद्वारा किमर्थं तस्य तु, स तु धीरः, तस्य तु ऋषिकाणां प्रेरणा एव कार्या, अतः सः करोति, तेन तद्भवति धीरत्वात्। अतः धीराणां सर्वेषां लोकेपि प्रेरणाद्वारा एव कार्यादिकं भवितुमर्हति। ये न धीराः तेषां कृते तु उपदेशः अनिवार्यरूपेण अपेक्षितः एव भवति। अतः सम्पूर्णजगदुपकाराय शास्त्रोपदेशः, तस्य तु प्रेरणा तु ऋषिकेशत्वात् धीरस्य अर्जुनस्य तस्य प्रेरणां करोतीत्यर्थः इत्यपि वक्तुं शक्यते।
यद्वा इति अपरमपि एकं व्याख्यानं दर्शयति अग्रे। सम्बन्धविशेषात् समनन्तरवाक्यपर्यालोचनया च परिहासार्थ औचित्यात् प्रहासाय पार्थकर्मकत्वमुक्तम्। सम्बन्धविशेषात् समनन्तरवाक्यपर्यालोचनया, समनन्तरवाक्यं किम्? अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे इत्येवं रूपेण उपपादयति। येषां विषये शोकः न कार्यः तद्विषये शोकं करोति, परन्तु भवदीयवचनादिषु सर्वत्रापि प्रज्ञावादः वर्तते। महाबुद्धिमान् यथा स्वकीयं विषयम् उपपादयति तथा त्वदीयः वादः अस्ति, प्रज्ञावादः अस्ति। नाम बुद्धिपूर्णः वादः, केवलं मूर्खवादः नास्ति। बुद्धिपूर्णः वादः, प्रज्ञापूर्णः वादः भवतां वर्तते, परन्तु अशोच्यानां विषये शोकः वर्तते। इत्याकारकं यत् समनन्तरवाक्यं वर्तते तत्पर्यालोचनया इदानीम् एतदीयं वचनम्, एतदीयं कथनं परिहासरूपमेव भवति। सः स्पष्टरूपेण प्रज्ञावादी, एवञ्च अशोच्यानां विषये शोकं करोति। तादृशवाक्यपर्यालोचनं कुर्मः चेत् सः बुद्धिमान् एव इति ज्ञायते। तादृशः युद्धात् विरतो भवति इति चेत् तत्र प्रहासो विना अन्यः कः भवति? तत्र तु प्रकर्षेण हासः एव भवेत्। अतः प्रहसन्निव इत्येवं रूपेण उपपादनमकरोत् इति ज्ञायते। परिहासस्य औचित्यं वर्तते इत्यर्थः। परिहासस्य औचित्यात् नाम उचितता एव नास्ति तत्र प्रहासं करोति इति वक्तुं न शक्यते। यतोहि तदीयवचनं तु प्रज्ञावादरूपं वर्तते। प्रज्ञावादं वदन् अशोच्यानां विषये शोकं करोति खलु। अतः ज्ञात्वा ये परं दोषं कुर्वन्ति तेषां विषये मूर्खोपपादनत्वं न भवितुमर्हति। भवान् तु मूर्खः इति वक्तुं न शक्यते। तद्विषये तु प्रहासं विना अन्यः मार्गो नास्ति। वयमपि लोके कुर्मः खलु व्यवहारादिषु। ये परं ज्ञात्वापि दोषं कुर्वन्ति तेषां विषये वयम् उपपादनं न कुर्मः, परस्परम् अन्यं कमपि आलोक्य हासमेव कुर्मः। अतः एवं रूपेण प्रहास औचित्यम् अत्र वर्तते इत्येवं रूपेण दर्शयन्ति। यत् प्रहास औचित्यात् प्रहासस्य पार्थकर्मकत्वमुक्तम्। पार्थकर्मकप्रहासः, पार्थमुद्दिश्य क्रियमाणम् इदं प्रहासम् इत्यर्थः। यद्वा प्रपन्नस्य दोषनिरीक्षणेन परिहास असम्भवात् शिष्यं प्रति पार्थकर्मकमुद्दिश्य, पार्थकर्मकत्वं चेत् पार्थेन तेन कृष्णेन क्रियमाण हासः। यद् पार्थः नाम कृष्णः तत्कर्मकप्रहासः अयं, सः एव खलु हसति येनमुद्दिश्य तद्दृष्ट्वा। अतः तत्कर्मकत्वं तत्र उपपादितं। यद्वा प्रपन्नस्य दोषनिरीक्षणेन परिहास असम्भवात् शिष्यं प्रति अध्यात्मोपदेशे परिहासमात्रानुपयोगं च अभिप्रेत्य पार्थशब्दः। पार्थं प्रपन्नमुद्दिश्य कुत्र अस्ति? तथा पार्थं सेनयोरुभयोर्मध्ये सीदमानमिदं वद परिहासवाक्यं वदन्निव कुत्र आगच्छति? अहं त्वा सर्वपापेभ्यो मोकृत्वे वाहं जातु नासं कुत्र आगतं? पार्थमालोक्य परमपुरुषः। यत् पार्थमालोक्य अयं पार्थसारथिः श्रीकृष्णः परमपुरुषः हासं करोति। तम् उद्दिश्य तत्कर्मकं, तम् उद्दिश्य
अयम् अहासः इत्यभिप्रायः। पार्थशब्देन अर्जुन एव अर्जुन एव सूच्यते, अर्जुन एव, अयं तु पार्थसारथिः खलु। पार्थकर्मकत्वम् इत्युक्ते अर्जुनस्य एव खलु। अर्जुनस्य पार्थकर्मकत्वम् पार्थकर्मकत्वम् उक्तम् इति चेत् अर्जुनस्य एव भवति खलु, कथं कृष्णस्य कर्मकत्वं। परिहासार्थ औचित्यात् प्रहासस्य पार्थकर्मकत्वमुक्तम्। पार्थकर्मक प्रहासः पार्थं दृष्ट्वा प्रहासं करोति, अतः तत्कर्मक प्रहासः चेत् एषः करोति इत्यर्थः। तस्य कर्म युद्धः न कर्म चेत् अत्र आब्जेक्ट्। पार्थकर्मक हासः केन क्रियते? पार्थसारथिना क्रियते। अत एव पार्थं प्रपन्नमुद्दिश्य पार्थमालोक्य एषः प्रहसति। कर्म कः अभूत् इति चेत् पार्थः कर्म अभूत्, आब्जेक्ट् अभूत्। कस्य कृते? हासस्य कृते। हासः केन कृतः? पार्थसारथिना कृतः, श्रीकृष्णेन कृतः। श्रीकृष्णः पार्थकर्मकं हासं करोति, तमालोक्य प्रहसति इत्यर्थः। कुतः? उत्तरवाक्यं पश्यन्तु, तत्र सः प्रज्ञावादी इत्येवं रूपेण ज्ञायते। प्रज्ञावादी भूत्वा अशोच्यानां विषये शोकं करोति इत्याकारकवचनम् अग्रे वर्तते। तत् जानाति सः श्रीकृष्णः, ज्ञात्वा अपि तद्विषये हासं करोति इति चेत् तत्र तु हासं विना अन्यत् किमपि कारणं न स्यात्। मूर्खभावेन तु तत्र प्रहासः नास्ति इत्यभिप्रायः। अतः पार्थकर्मकत्वम् उक्तम् इत्येतत् समीचीनं। तत्र यद्वा प्रपन्नस्य दोषनिरीक्षणेन परिहास असम्भवम्। प्रपन्नः एषः, प्रपन्नः चेत् तद्विषये दोषम् आलोक्य परिहासः न सम्भवति। ये प्रपन्नाः तेषां विषये तु दोषमालोक्य परिहासादिकं न कर्तव्यं। लोकेपि एवमेव भावः वर्तते। कदाचित् वयं हासं कुर्मः चेत् सः भागवत अपचारः इत्येवं रूपेण भवति। एवञ्च प्रार्थमुद्दिश्य तद्विषये प्रपन्नविषये एषः परिहासं करोति खलु इति चेत् शिष्यं प्रति, परन्तु अहं पार्थः अयं प्रपन्नः परन्तु शिष्यरूपेण विद्यमानः, शिष्यं प्रति अध्यात्म उपदेशे अध्यात्मोपदेशे परिहासमात्र अनुपयोगञ्च अभिप्रेत्य। परिहासः अत्र शिष्यविषये साक्षात् परिहासः इत्याकारः उपयुक्तः न भवति। अतः पार्थमालोक्य परमपुरुषः नाम केवलं परिहासः इत्याकारकं तत्र प्रपन्नानां विषये एषः हासं करोति इत्येवं रूपेण तु युक्तं नास्ति। प्रपन्नानां विषये तु न भवेत्। परन्तु इदानीं सर्वेपि प्रपन्नाः एव न, अयं तु प्रपन्नः शिष्यरूपेण विद्यमानः अशोच्यानन्वशोचन् वर्तते। अतः एतस्य पार्थस्य शिष्यस्य विषये एव अयं हासः, न सामान्येन सर्वेषां प्रपन्नानां विषये हासः सम्भवति। अतः केवलं पार्थरूपप्रपन्नः शिष्यः यो वर्तते तद्विषयकहासः एव अयं। सामान्यरूपेण शरणागतानां सर्वेषां विषये हासः इत्येवं रूपेण नियमः न ग्राह्यः, केवलम् एतद्विषयकमेव इति स्पष्टयितुम् आचार्यैः पार्थमालोक्य अयं परमपुरुषः प्रहसन्निव अकथयति इत्येवं रूपेण उपपादयन्ति। अन्यथा मूले पार्थः इत्याकारकशब्दः नास्ति। पार्थम् इत्येवं रूपेण तमुद्दिश्य इति शब्दो नास्ति। अत्र तु एवं रूपेण उपपादयन्ति इति चेत् तत्र कारणम् इदमपि स्यात् इत्येवं रूपेण दर्शयन्ति इत्यर्थः। यद्यपि शरणागतानां विषये
प्रहासः न योग्यः तथापि एतस्य विषये अशोच्यानां शोको वर्तते इत्याकारकांशः अग्रे सूच्यमानः वर्तते अतः तद्विषये एव अयं हासः सम्भवति यद्यपि शरणागतः शिष्यः इति तद् व्यञ्जयितुं तत् स्पष्टयितुम् अत्र पार्थम् आलोक्य एषः परमपुरुषः शरणागतं तं शाधिमां त्वां प्रपन्नम् इत्येवं रूपेण आगतमपि तम् उद्दिश्य प्रहासं करोति इत्यभिप्रायः इति दर्शयन्ति पार्थ अतः प्रहसन्निवेत्यनेन फलितं सरसत्वम् अतः प्रहसन्निव इत्येवं रूपेण उक्तं प्रहासमकरोत् इत्येवं रूपेणापि नोक्तं प्रहसन्निव हासं कुर्वन्निव उपदेशमकरोत् इत्यभिप्रायः प्रहसन्निव इत्यनेन फलितं सरसत्वं सुग्रहत्वं निखिलनिगमान्त गह्वरनीलस्य महतो अर्थजातस्य अनायासभाषणम् अयम् उपदेशः सामान्यः नास्ति अध्यात्मोपदेशः इति चेत् साक्षात् उपनिषत्सारसर्वस्वरूपेण विद्यमानः अतः स्पष्टयन्ति निखिलनिगमान्तगह्वररूपेण गुह्यरूपेण विद्यमानस्य निलीनस्य अर्थतत्त्वस्य अत्यन्तं रहस्यरूपेण विद्यमानस्यापि अर्थतत्त्वस्य अत्र एतस्य प्रपन्नस्य उद्देशेन सरसरूपेण आनन्देन सरलया भाषया साक्षात् सर्वेषां कृते यथा बोधः भवेत् तथा उपपादनमकरोति इत्यभिप्रायः महतो अर्थजातस्य अनायासभाषणं गीतारूपेण इदं शब्दस्य इदं वचः इदं शब्दस्य कोऽर्थः गीतार्थः कस्मादारभ्य कं पर्यन्तम् इति चेत् तद् स्पष्टयन्ति न त्वेवाहम् इत्यारभ्य तत् अन्तपर्यन्तम् इत्यर्थः नाम अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इत्येतावत्पर्यन्तं भागम् इदम् इत्यनेन दर्शयति वक्ष्यमाण समस्त भगवद्वाक्यविषयत्वं भगवद्वाक्यविषयम् इति चेत् भगवद्गीता इत्यर्थः इङ्गितेनापि विवक्षितसूचनं च दर्शयति परिहासे इत्यादिना इङ्गितेनापि यद्यपि सः अभिप्रायः तत्र विद्यमानः इति इङ्गितः इति चेत् ज्ञातः इत्यर्थः ज्ञातमेव पुनः उपपादयति इति चेत् तत् किमर्थम् इति दर्शयति इङ्गितेनापि विवक्षितसूचनं दर्शयति किमर्थमिति चेत् परिहासे इत्यादिना परिहासवाक्यं वदन्निव यत् परिहासवाक्यं वदन्निव आत्मपरमात्म याथात्म्यप्राप्त्युपायभूत यत् कर्मयोगज्ञानयोगभक्तियोगगोचरं गीतावचनम् उपनिदेश वचनम् उवाच इत्यर्थः अशोच्यान् इति श्लोकस्यापि उपदेशार्थावधान परिहासच्छायतया शास्त्रावतरणमात्रत्वेन साक्षात् शास्त्रत्वाभावात् न त्वेव यद्यपि तदग्रिमः श्लोकः 11 श्लोकः सः अशोच्यान् अन्वशोचस्त्वम् इत्यस्ति तत्रापि भगवद्वाक्यमेव श्रीभगवानुवाच इत्येव वर्तते तस्यैव वचनं तथापि सः साक्षात् अध्यात्मोपदेशरूपेण न भवति सः प्रहासः यो वर्तते तस्य मूलं किम् इत्येवं रूपेण सूचयति अशोच्यानां शोकः भाषणं तु प्रज्ञावादरूपेण वर्तते अतः मया भवत्कृते अध्यात्मोपदेशः कार्यः इति पूर्वं यत् अवतरणिकारूपेण वर्तते तद्भागस्य कृते एव एतदपि उपोद्बोधकरूपेण वर्तते अतः उपदेशे एतन्नान्तर्भवति प्रत्युत अवतारिकायाम् अन्तर्भवति अतः अशोच्यानन्वशोचस्त्वम् इत्यारभ्य तत्र अहं त्वा सर्वपापेभ्यो इत्येतावत्पर्यन्तम् इति नोक्तम् अपि तु न त्वेवाहं जातुनासम् इत्यारभ्य
अहन्त्वा सर्वपापेभ्यो इत्येतावत्पर्यन्तमेव गीतोपदेशः। तर्हि 11 श्लोकः अपि नाम अवतरणिकायामेव उपोद्बलकरूपेण अन्वितं भवति। यद्यपि भगवद्वचनं तत् तथापि तत् अवतरणिकायामेव अन्तर्भवति इति कृत्वा एव एतत् उपदेशवचनम् एतस्मादारभ्य इत्येवं रूपेण स्फुटम् अस्मत्कृते दर्शितम् आचार्यैः इत्यभिप्रायः। साक्षात् शास्त्रत्वाभावात् नत्वेवाहम् इत्यारभ्य इत्येवं रूपेण उपपादितम् इत्यर्थः। यद्वा अत्र अशोच्यान् इति श्लोकः प्रहसन्निवेत्यस्य विषयः। तदेव उक्तम्। अशोच्यान् इति श्लोकः प्रहसन्निव इत्यस्ति खलु, तस्य कृते विषयः। शोकः किमर्थम्, अहासः किमर्थम् इति चेत् प्रज्ञावादभूयिष्ठवचनं परन्तु अशोच्यानां विषये शोकः इति विरुद्धरूपेण विद्यमानत्वात् तत्र प्रहासः कार्यः भवति इत्यभिप्रायः। नत्वेवाहम् इत्यादिकम् इदं शब्दार्थः। इदम् इति चेत् इदं वचः इति चेत् नत्वेवाहम् इत्यारभ्य सर्वधर्मान् इत्येतावत्पर्यन्तं नाम भगवद्गीताविषयः इत्यर्थः इति। यद्वा अत्र माशुचः इत्येतदन्तं भक्तियोगगोचरम् इति निर्देशः। मोक्षयिष्यामि माशुचः इत्येतदन्तम् इति माशुचः इत्येतदन्तं भक्तियोगगोचरम् इति निर्देशः। नाम तावत्पर्यन्तमपि किम् उपदिश्यते इति चेत् भक्तियोगगोचरं तत्त्वं यद्वर्तते तदुपदिश्यते। किं तत्त्वम्? अध्यात्मतत्त्वम् उपदिश्यते, आत्मतत्त्वम् उपदिश्यते इत्यर्थः। तत् केन गोचरी भवति इति चेत् साक्षात्कारयोग्यम् इति चेत् भक्तियोगेनैव तत् साक्षात्कारगोचरं भवति इत्यभिप्रायः। इति साक्षात्कार अर्हं सर्वसाधकस्यापि चरमश्लोकोक्तप्रपदनस्य प्रकृतान्वयेन भक्तिविरोधिनिवर्तकतया उदाहरिष्यमाणत्वात्। चरमश्लोके प्रपतनं प्रोक्तं, प्रपत्तिः उक्ता, तत् सा प्रपत्तिः भक्तियोगगोचररूपेण उपपाद्यते वा इति चेत् सत्यं। यत् भक्तिविरोधी नास्ति एतत् प्रपदनमित्याकारकं। प्रपन्नः अभवत् चेत् भक्तिः अपि नापेक्षिता इत्येवं रूपेण कदाचित् चिन्तयन्ति चेत् सा भक्तिः प्रपदनस्य कृते विरोधी नास्ति। भक्तिरस्ति चेदेव प्रपदने रतिरपि आयाति। अतः भक्तियोगः कदापि प्रपदनस्य कृते विरोधी नास्ति। केचन वदन्ति प्रपदनं कृतं चेत् भक्तियोगः नापेक्षितः, नाम भगवतः निरन्तर अनुसन्धानमेव नापेक्षितम् इति। वस्तुतः किम् इति चेत् येषां कृते भगवतः निरन्तर अनुसन्धानयोग्यता भवति ते एव प्रपदनशीलाः भवन्ति। सर्वे तु न प्रपदने इच्छामेव न धारयन्ति खलु, कदाचित् नाटकरूपेण कुर्युः, परन्तु ते एव प्रपदनं कुर्वन्ति ये च भक्तियोगे रताः भवन्ति। अतः भक्तियोगः इत्याकारकः प्रपदनस्य कृते विरोधी न। केचन वदन्ति प्रपत्तिः उक्ता भवत्कृते भक्तियोगोऽपि नापेक्षितः, अतः उपासनमेव नापेक्षितम्, अतः प्रपन्नः अभवत् चेत् अलं केवलम् इत्येवं रूपेण उपपाद्य एतस्य मतस्य कदाचित् परिहासरूपेण उपपादनादिकं कुर्वन्ति। तदानीं तेषां सविधे इदम् अस्माभिः अवगन्तव्यं। वस्तुतः अयं भक्तियोगः प्रपदनस्य विरोधी नास्ति, प्रत्युत प्रपदनस्य कृते भक्तियोगः अनुकूल योगः एव। तदस्ति चेदेव प्रपदने अपि अस्मत्कृते प्रवृत्तिः भवति इत्यर्थः। भक्तिविरोधिनिवर्तकतया अग्रे उदाहरिष्यमाणत्वात् अत्र भक्तियोगगोचरं तत् वचनं नाम श्रीमद्भगवद्गीतावचनम् उवाच इत्येवं रूपेण अर्थः इति। अनेन दशमः श्लोकः अपि पूर्णरूपेण व्याख्यातः। तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये